अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम्। यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। मानत्वं भगवन्मतस्य महतः पुंसस्तथा निर्णयस्तिस्सस्तिस्सिद्धयः आत्मसंविदखिलाधीशानतत्त्वाश्रयाः। गीतार्थस्य च सङ्ग्रहस्तुतियुगं श्रीश्रीशयोरित्यमून् युद्ग्रन्थाननुसन्दधे यतिपतिस्तं यामुनेयन्नुमः। श्रीमद्वेङ्कटनाथेन यथाभाष्यं विधीयते भगवद्यामुनेयोक्तगीतासङ्ग्रहरक्षणम्। स्वधर्मज्ञानवैराग्यसाध्यभक्तेकगोचरः नारायणः परं ब्रह्म गीताशास्त्रे समीरितः। ज्ञानकर्मात्मिके निष्ठे योगलक्ष्ये सुसंस्कृते आत्मानुभूतिसिद्धर्थे पूर्वषट्के न चोदिते मध्यमे भगवत्तत्त्वयाथाज्ञावाप्तिसिद्धये ज्ञानकर्माभिनिर्वर्त्यो भक्तियोगप्रकीर्तितः। प्रधानपुरुषव्यक्तसर्वेश्वरविवेचनं कर्मभिर्भक्तिरित्यादि पूर्वशेषोऽन्तिमोदितः। अस्थानस्नेहकारुण्यधर्माधर्मधिया कुटुम्बार्थं प्रपन्नमुद्दिश्य शास्त्रावतरणं कृतम्। यति परिवृढो यद्गीतानामतर्भेदं यथा निगमपरिषन्नेदीयां सन्निरामयमाधयं जननपदवीयातायातश्रमापहरान् धियं जनयतु सर्वे देवः श्रीमान् धनञ्जयसारथिः। अनुचितपदवीभिश्चिन्तयित्वा प्रयातान्यलमलमतिमात्रत्रातनिं चिन्ताविशालैः उपनिषदमुदारामुद्भवन् पाण्डवार्थं शरणमुपगतान्नस्त्रायते शार्ङ्गधन्वा। सन्तः सारथिहश्चित्ततमप्रमथिनीमिमां भजन्तु भगवद्गीताभाष्य तात्पर्यचन्द्रिकाम्। यत्पदाम्भोरुहध्यानविध्वस्ताशेषकल्मषः वस्तुतामुपयातोऽहं यामुनेयन्नमामितम्। त्रैपणिपारम्। अथ अध्यायशेषस्य सङ्कलितार्थमाह सत्विति। स तु पार्थो महामनाः परमकारुणिको दीर्घबन्धुः परमधार्मिकः सभ्रातृको भवद्भिः अतिघोरैर्मारणैर्जतु गृहदाहादिभिः असकृद्वञ्चितोऽपि परमपुरुषसाहाय्येनात्मना हनिष्यमाणान् भवदीयान् विलोक्य बन्धुस्नेहेन परया कृपया धर्माधर्मभयेन च अतिमात्रसन्न सर्वाङ्गः सर्वथा अहं न योत्स्यामि इत्युक्त्वा बन्धुविश्लेषजनितशोकसंविग्नमानसः सशरं चापं विसृज्य रथोपस्थ उपाविशत्। कट्टार्दा वरदा तुशब्देन पूर्वोक्तप्रकारात् दुर्योधनात् वक्ष्यमाणप्रकारविशिष्टस्य पार्थस्य विशेषं स कौन्तेयः इत्यनेन अभिप्रेतं द्योतयति। स तु पार्थो महामनः इत्युक्तम्। स तु पार्थः नाम
पार्थस्य विशेषम् अत्र दर्शयति। कीदृशः अयं पार्थः? कुन्तीपुत्रोऽयं पार्थः। स कौन्तेयः इति यत् पूर्वम् उपपादितमासीत् भाष्यकारैः तदेव उपादाय दर्शयति। कौन्तेयः कीदृशः? महामनः, दीर्घबन्धुः, असकृद्वञ्चितोऽपि परमकारुणिकः। एतान् भवदीयान् विलोक्य इति धृतराष्ट्रं किञ्चिदिव नोदयन् वक्ति। बन्धुव्यपदेशमात्रयोग्य शत्रुवध अनिच्छया। यद्यपि भवदीयाः सर्वेपि शत्रवः, भवत्पुत्राः सर्वेपि, भवत्सहिताः सर्वेपि शत्रवः एव, हन्तुं योग्याः एव, तथापि बान्धवः इति अस्ति खलु शब्दः। स च बन्धुशब्दः केवलं व्यपदेशमात्रम्। बन्धुः इति भवति चेत् सः तस्य कदापि हनन इच्छां न दर्शयति। इदानीं तु एते सर्वेपि कौरवाः केवलं व्यपदेष्टुं बन्धवः, वक्तुमेव बन्धवः। वस्तुतः बन्धुगुणः तेषु नास्ति। कुतः नास्ति? यतोहि ते सर्वेपि एतान् पाण्डवान् जतुगृहदाहादिद्वारा बहुत्र हननार्थं वञ्चनादिकञ्च बहुधा कृतम्। अतः व्यपदेष्टुमेव बन्धवः, वस्तुतः बन्धवः न इति दृष्ट्या एषः दर्शयति स तु पार्थः व्यपदेशमात्रं बन्धवः इत्येवं रूपेण विचिन्त्य इत्यर्थः। बन्धुव्यपदेशमात्रयोग्य शत्रुवध अनिच्छया। बन्धवः खलु, बान्धवाः खलु, अतः एते हन्तुं योग्याः न अस्माभिः हन्याः इमे इति अनिच्छया सः स्वीयं सशरं चापं विसृज्य रथोपस्थ उपाविशत् इति दर्शयन्ति। अनिच्छया विजयादिकमपि त्रैलोक्यराज्यावधिकमपि, नाम त्रैलोक्यराज्यसमम् इदं विजयादिकं, कौरवविजयादिकं तत्सममपि इदं केवलं तृणतुल्यरूपेण तृणाय मन्यते। कः? एषः अर्जुनः। व्यपदेशमात्रं बन्धुत्वं वर्तते, तथापि एते बान्धवाः अस्माभिः न हन्याः इति त्रैलोक्यराज्यसुखमपि निखिलं तृणाय मन्यते। अतः एषः अर्जुनः महामनः। महत् मनः यस्य सः महामनः। विपुलं मनः, विस्तृतं मनः, उदारपूर्णं मनः, पूर्णरूपेण उदारपूर्णं। यद्यपि शत्रवः तथापि वक्तुमात्रमेव बन्धवः। तत्तादृशान् भवदीयान्
हन्तुम् अनिच्छया त्रैलोक्यविजयमपि तृणाय मन्यते खलु एषः अर्जुनः। अतः अयमर्जुनः महामनाः। अतः भाष्यकाराः उपपादनवेलायां वक्ति स तु पार्थः महामनाः। पुनः कीदृशः? परमकारुणिकः। महामनाः भूत्वा एव वक्ति खलु न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च। न केवलं तावदेव किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा। शत्रूणामप्यसौ दुःखं न सहते। अतः परमकारुणिकः। कारुण्यं कुत्र भवति? स्वस्मात् परस्मिन् यस्मिन् कस्मिंश्चिदपि दुःखम् इत्येवं रूपेण आयाति चेत् तत् सोढुमेव न शक्नोति। सः करुणामूर्तिः। वक्तुमात्रमेव बन्धुरूपेण विद्यमानाः इमे सर्वेपि कौरवाः पूर्णरूपेण शत्रवः एव। तथापि तेषु कारुण्यं प्रवहते। अतः अयं परमकरुणालुः परमकारुणिकत्वोक्तिः। किमिति? परमकारुणिकः इति। केवलं बन्धुर्नायं दीर्घबन्धुः। कोऽयं दीर्घं बन्धौ दीर्घत्वं। किमिदं दीर्घत्वं बन्धौ इति चेत् भविष्यति विद्यमानम् अपि निखिलम् इदानीं चिन्तयति। यदि अहम् एतान् हनिष्यामि तदानीम् एतेषां कौरवाणां धर्मपत्न्यः सर्वाः अपि पूर्णरूपेण धर्मविमुखाः भवन्ति। साङ्कर्यादिकं समुपजायते। पूर्णरूपेण एषः मार्गः एव प्रनष्टः भवति। अतः अयं सुदीर्घं चिन्तयति। अतः दीर्घबन्धुः। किमिति? कृपया परयाविष्टः विषीदन्तमिदं वचः। अत्यन्तं परमकरुणया इदं वचः सः अकथयत्। किमकथयत्? एतान् पश्य। एते सर्वेपि बान्धवाः पितरः पितामहाः पितृनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीन् एतेषामेव खलु हननं भवति। यदि ते हननं कुर्युः तर्हि अस्मदीयाः एते बान्धवाः हताः भवन्ति। यदि च वयं तान् हनिष्यामः तदानीम् अस्मदीयानां हस्तात् एते एव भ्रातरः पितरः पितामहाः हताः भवन्ति। अनेन किं भवति इति चेत् अन्ततो गत्वा गच्छति वदति खलु एते तु मूर्खाः न पश्यन्ति परन्तु अस्माभिः आलोकनीयं खलु। कुलक्षयो भवति। कुलधर्माः सर्वेपि नष्टाः भवन्ति। अधर्मः जागर्ति। अधर्मोऽभिभवत्युत। कुलस्त्रियः प्रदुष्यन्ति। स्त्रियः दुष्टाः भवन्ति। वर्णसङ्करः जायते। साङ्कर्यन्तु ये परं साङ्कर्यम् उत्पादयन्ति तेषां कृतेऽपि नरकः। येषां तु साङ्कर्यं भवति तेऽपि नरकं प्राप्नुवन्ति। अतः वदति कुलघ्नानां कुलस्य च नरके वासः नियतः। अतः तावद्दूरं चिन्तयति। अतः अयं दीर्घबन्धुः। सन्ति बान्धवाः अनेके। तत्तत्कालीनं सुखादिकमेव केचन पश्यन्ति परन्तु केचन बान्धवाः अनुभविनः तादृशाः भवन्ति।
सुदीर्घं चिन्तयन्ति, पूर्वम् अपरं निखिलमपि पश्यन्ति चिन्तयन्ति, तत्तादृशाः दीर्घबन्धवः। एवम् अयम् अर्जुनः केवलं महामनाः न, परमकरुणामूर्तिः अपि केवलं न, अपि च दीर्घबन्धुः। पश्यन्तु, भाष्ये दर्शयन्ति वेदान्तदेशिकाः, पितॄनथ पितामहान् आचार्याः पितरः पुत्राः इत्याद्युक्त स्नेहविषयप्राचुर्यं, स्नेहविषये अत्यन्तं प्राचुर्यं, एते बान्धवाः, एते पुत्राः, एते कुलस्त्रियः, एताः कुलस्त्रियः इति निखिलमपि दर्शयति। अतः दीर्घबन्धुशब्देन एतद् यद्वा बन्धुना महापकारे कृतेपि स्वयं न शिथिलबन्धुः, अतः दीर्घबन्धुः। बान्धवाः इमे, तैः तु अपकारः कृतः, तथापि तेषु विद्यमानम् अपकारं दोषं यः न पश्यति सः दीर्घबन्धुः। नाम भविष्यमपि विचिन्त्य तेषु विद्यमानं दोषं येषः न पश्यति खलु अर्जुनः। अतः वदति खलु, यद्यप्येते न पश्यन्ति, किमर्थं? लोभोपहतचेतसः। एतेषां कौरवाणां चेतांसि लोभेन, क्रोधेन, भयेन, अन्यान्यकारणेन पूर्णरूपेण अपहतम्। अतः ते तु न पश्यन्ति। अस्माकं तु चेतः मनः न हतं खलु, अतः अस्माभिः किमर्थं न चिन्तनीयम्? अतः स्पष्टयति, अतः वा दीर्घबन्धुशब्दः अत्र प्रोक्तः इत्यभिप्रायः। सर्वान् बन्धून् अवस्थितान् विद्यमानान् निखिलान् अपि आलोक्य वक्ति, हे कृष्ण, स्वजनं हि कथं हत्वा सुखिनः स्याम। सर्वेपि बान्धवाः खलु, एतेषां हननं कृत्वा वयं वा कथं सुखिनः भवामः? सुखम् इत्यायाति चेत् बन्धुभिः सह विनियोज्य क्रियमाणः भोगविशेषः एव खलु। यदि बान्धवाः एव न भवन्ति, कैः सह मया सुखभोगः अनुभोक्तव्यः? न पुत्राः, न पौत्राः, न पितरः, न पितृव्याः, एकोऽपि नास्ति इति चेत् तदानीं तत्तादृशं सुखं किमर्थं वा, किं प्रयोजनाय भवति? अतः एते यद्यपि दुष्टाः, सत्यम्, एते आततायिनः, आततायिनमायान्तं हन्यादेव विचारयन् अग्निदो गरदश्चैव, पूर्णरूपेण आततायि लक्षणं एतेषु वर्तते। यद्यपि एते हन्तुं योग्याः, परन्तु किं कुर्मः, सर्वेपि बान्धवाः खलु। एतान् हत्वा वयं कथं वा सुखभोगादिकम् अनुभोक्तुं वा शक्नुमः? अनुभवसमयेऽपि सर्वदा सर्वथा एतेषामेव खलु बन्धूनां, पुत्रपौत्रादीनां, पितृव्यादीनां, पितामहादीनां स्मरणं भवति। न हि संस्मरणे भोगादिकं शक्यम्। एते बान्धवाः चेत् अत्यन्तं निकटबान्धवाः, पुत्राः पौत्राः, पुत्रशोकं निरन्तरं, यावन्मरणं तत् शोकादिकं तु सततं भवत्येव खलु। सुखं तु केवलं नाममात्रं भवति, भोगो न भवितुमर्हति। अतः कथं वयं हनिष्यामः? आततायिपक्षस्थानामपि आचार्यादीनाम् अहन्तव्यत्वात्। एते यद्यपि आततायिपक्षस्थाः, परन्तु एते आचार्यादयः खलु। आचार्याः पितरः पुत्राः पौत्राः, अतः
तेषां तु हन्तव्यत्वं न भवति, अपि तु अहन्तव्यत्वमेव। न हन्तुं योग्याः इमे आचार्यप्रभृतयः। तत्तु वारं वारम् अस्माभिः अनुसन्धेयं खलु। कुलक्षयादिजनित अधर्मपारम्पर्यदर्शनाच्च यदि च हननं भवति तदानीं कुलस्यैव क्षयः। अस्मत्कुले विद्यमानानामेव पुत्रपौत्रादीनां पितृव्यादीनामेव नाशः, अतः क्षयः। कुलक्षये प्रणश्यन्ति कुलधर्माः। के धर्माः? सामान्यधर्माः न इमे कुले आगताः सनातनाः। कदा अस्माकं कुले एषः धर्मः आगतः इति वयं गणयितुमेव न शक्नुमः। तत्तादृशनुरूपेण निरन्तररूपेण आयाति अयं धर्मः। तादृशः सनातनधर्मः नष्टो भवति खलु। अनादिधर्मः आदिमेव न जानीमः, तादृशं धर्माचरणादिकं वर्तते अस्माकं कुले, सर्वेषां कुले वर्तते। अतः कुलधर्माः नष्टाः भवन्ति। कुलधर्मस्य आधारेणैव ग्रामधर्मो भवति, ग्रामधर्मस्य आधारेणैव राष्ट्रधर्मः राज्यधर्मः भवति। स एव खलु ऋषिधर्मः, स एव खलु ब्राह्मणादिवर्णधर्माः अपि, अन्यः कोऽपि नास्ति सः। अतः ते सः सर्वोऽपि नष्टो भवति। अतः दर्शयन्ति कुलक्षयादिजनित अधर्मपारम्पर्यदर्शनाच्च तदानीम् अनुपहतरूपेण अधर्मः एव अभिवर्धितो भवति, धर्मः न जागरितः एव भवति। एकत्र कर्तितः चेत् तदानीं सः अनुस्यूतरूपेण गन्तुमेव न शक्नोति। अतः अयं सामान्यधार्मिकः नास्ति, अर्जुनः परमधार्मिकः। अतः धर्मविषयकं तादृशं विचिन्तनं दीर्घरूपेण चिन्तयति, पूर्वापरादिकमपि निखिलमपि चिन्तयति। अतः परमधार्मिकः अयं पार्थः। बन्धुस्नेहेन भवत्सु विद्यमानं कृतघ्नतादिकमपि अस्ति, तथापि आततायिवध अनुज्ञानम् आचार्यादिव्यतिरिक्तविषयम् इत्यर्जुनस्य भावः। सत्यम्, आततायिनमायान्तं हन्यादेव अविचारयन्, विचारोऽपि न कार्यः, तेषां हननं कर्तव्यम्। पुत्र दारादीनाञ्च एषः चौर्यं कर्तुं प्रवृत्तः। अग्निना दाहः विषप्राशनार्थमपि प्रयत्नः विविधरूपेण कृतः। अतः एते आततायिनः एव। सत्यम्, आततायिनत्वं वर्तते, तथापि आततायित्वम् आचार्यादिभिन्नविषयकमेव। यदि आततायिनः आचार्याः भवन्ति, यदि आततायिनः बान्धवाः भवन्ति, यदि आततायिनः पितृव्याः भवन्ति, यदि आततायिनः पुत्राः पौत्राः इत्येवं रूपेण बन्धुवर्गे भवन्ति, तदानीं तु बहुधा चिन्तनीयम्। तत्तादृशाः आततायिनः भवन्ति चेदपि तेषां हननं तु न कार्यमेव इति अर्जुनस्य अभिप्रायः। परन्तु अग्रे सः पार्थसारथिः पूर्णरूपेण एतत् उपपाद्य तत्कृते निरूपयति। परन्तु इदानीं तद्मनसि विद्यमान भावं पूर्णरूपेण तदीयशब्दानेव उपादाय व्याख्याय दर्शयन्ति भाष्यकाराः इति एते गीतार्थसङ्ग्रहे यद् गीताभाष्यतात्पर्यचन्द्रिकायां
वेदान्तदेशिकाः भाष्यकारवचनस्य भावं विस्तारयन्ति। यद्यपि आतता इवध अनुज्ञानम् आचार्यादि व्यतिरिक्त विषयम्, अतः एषः एवं रूपेण भावं धारयति इत्यभिप्रायः। सभ्रातृक इति परमधार्मिकः सभ्रातृको भवद्भिः अतिघोरैर्मारणैः वञ्चितोऽपि नायमेकः एवं विधः। एतस्मिन् एकस्मिन्नेव एवं भावः वर्तते, अन्येषु नास्ति इति न, सर्वेपि तादृशाः एव। अतः सभ्रातृकः सः एवं चिन्तयति, नाम एकस्य भावः पञ्चसु विस्तारितो भवति। यद्यपि भीमस्य मनसि एव न भवति, तदीयशब्दानाम् आलोकनेन वयं पश्यामः, तथापि भीमः ज्येष्ठस्य एतस्य अभिप्रायः इति चेत् तमनुवर्तयति। यद्यपि नकुलसहदेवयोर्मनसि एव न स्यात्, तथापि ज्येष्ठस्य एतस्य अभिप्रायः इति चेत् तदानीं तस्य भावमेव इमौ द्वावपि नकुलसहदेवौ अनुसरतः। अतः एकभावेनैव एतेषां पञ्चानां स्थितिरासीत्। अतः अयं भावः अर्जुनस्य इति चेत् सः तदीयं चिन्तनमिति चेत् पञ्चशानामेव एतेषां चिन्तनं। अतः सभ्रातृकः सः चिन्तयति इत्यभिप्रायः। नायमेकः एवं विधः किन्तु सर्वेपि पाण्डवाः इति भावः एतेन अस्मान् नः वयम् अस्माभिः इत्यादिभिः उक्तं सङ्गृहीतम्। अस्मान् इति बहुत्र वदति, नः इत्येवं रूपेण चिन्तयति, स्याम इति वक्ति। कथं वयं सुखिनः स्याम इति वदति। स्वयं एकाकी चेत् अहं कथं सुखी स्याम् इति कथयेत्, एवं न वदति। वयं कथं सुखिनः स्याम। अतः एतादृश बहुवचनप्रयोगादिकं यद्वर्तते अर्जुनविषयकं गीतायां, तत्सर्वं समालोड्य आचार्याः वदन्ति सभ्रातृकः इत्येवं रूपेण। यद्वा न केवलं स्व अपकारमात्र अनादरदोषः अनादरादेशः बन्धुवदादिकम् उपेक्षते, अपितु आसन्नतर आचार्यादिस्थानीय बहुमतिस्नेहदयादि विषय धर्मराज द्रौपद्याद्यपकारेऽपीति भावः। तत्कथमिति अग्रिमे वर्गे आलोकयामः इति मन्ये। पश्यन्तु, भवतां रेकार्डिङ्ग् भवति वा, दर्शनं भवति वा, श्रवणमस्ति वा इति।